श्रीगुरुभ्यो नमः। हरिः ॐ ॐ ब्रह्ममेतु मां मधुमेतु मां ब्रह्ममेव मधुमेतु मां यास्ते सोम प्रजावत्सो भीस्तो अहम् दुष्वप्नहं दुरुष्वः यास्ते सोम प्राणाग्स्ताञ्जुहोमि त्रिसुपर्णमयाचितं ब्राह्मणाय दद्यात् ब्रह्महत्यां वा एते घ्नन्ति ये ब्राह्मणास्त्रिसुपर्णं पठन्ति ते सोमं प्राप्नुवन्ति आसहस्रात् पंक्तिं पुनन्ति। ॐ ब्रह्ममेधया मधुमेधया ब्रह्ममेव मधुमेधया अद्यानो देवसवितः प्रजावत्सा वीस्सौभगं परा दुष्वप्नियगुंसुव विश्वानि देवसवितर्दुरितानि परासुव यद्भद्रं तन्मासुव मधुवातारुतायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्त्वोषधीः मधुनक्तमुतोषसि मधुमत्पार्थिवं रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माध्वीर्गावो भवन्तु नः य इमं त्रिसुपर्णमयाचितं ब्राह्मणाय दद्यात् भ्रूणहत्यां वा एते घ्नन्ति ये ब्राह्मणास्त्रिसुपर्णं पठन्ति ते सोमं प्राप्नुवन्ति आसहस्रात् पङ्क्तिं पुनन्ति। ॐ ब्रह्ममेधवा मधुमेधवा ब्रह्ममेव मधुमेधवा ब्रह्मादेवानां पदवीः कवीनां ऋषिर्विप्राणां महिषो मृगाणां तेनो गृध्राणागुस्वधतर्वना नागुं सोमः पवित्रमत्येतिरेभन् अगुंसुचिषद्वसुरन्तरिक्षसद्धोता वेदिषदतिथिर्दुरोणसत् नृषद्वरसदृतसद्व्योमसदब्जा गोजा ऋतजा अद्रिजा ऋतं बृहत् रुचेत्वा रुचेत्वा समित्स्रवन्ति सरितो न धेनाः अन्तर्हृदा मनसा पूयमानाः घृतस्य धारा अभिचाकशीमी हिरण्ययो वेतसो मध्य आसाम् तस्मिन् सुपर्णो मधुकृत्कुलायि भजन्नास्ते मधुदेवताभ्यः तस्यासते हरयः सप्ततीरे स्वधान् दुहाना अमृतस्य धारा य इदं त्रिसुपर्णमयाचितं ब्राह्मणाय दद्यात् वीरहत्यां वा एते घ्नन्ति ये ब्राह्मणास्त्रिसुपर्णं पठन्ति ते सोमं प्राप्नुवन्ति आसहस्रात् पङ्क्तिं पुनन्ति। ॐ